श्रीसिद्धान्तसुपाठिका मुनिवराः रत्नत्रयाराधका पञ्चैते परमेष्ठिनः प्रतिदिनं कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् श्रीमन्नम्रसुरासुरेन्द्रमुकुट प्रद्योतरत्नप्रभा भास्वत्पादनखेन्दवः प्रवचना बोधिन्दवः स्थायिनः ये सर्वे जिनसिद्धसूर्यनुगतास्ते पाठकाः साधवः स्तुत्या योगिजनैश्च पञ्चगुरवः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् सम्यक् दर्शनबोधवृत्तममलम् रत्नत्रयं पावनम् मुक्ति श्रीनगराधिनाथ जिनपत् युक्तोपवर्गप्रदः धर्मः सूक्तिसुधा च चैत्यमखिलम् चैत्यालयं श्यालयम् प्रोक्तं च त्रिविधं चतुर्विधमपि कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् नाभियादिजिनाः प्रशस्तवदनाः ख्याताश्चतुर्विंशतिः श्रीमन्तो भरतेश्वरप्रभृतयो ये चक्रिणो द्वादश ये विष्णु प्रतिविष्णुलाङ्गलधरा सप्तोत्तरा विंशतिः त्रैकाले प्रथितास्त्रिषष्टिपुरुषाः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् ये सर्वोषधिरेद्धयः श्रुततपो वृद्धिङ्गताः पञ्चये ये चाष्टाङ्गमहानिमित्तकुशलाश्चाष्टौवियच्चारिणः पञ्चज्ञानधरास्त्रयोऽपि बलिनो ये बुद्धिरिद्धीश्वरा सप्तैते सकलार्चिता गणभितः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् ज्योतिरव्यन्तर्भावनामरग्रहे मेरोकुलाद्रौ स्थिताः जम्बूशाल्मलिचैत्यशाखेषु तथा वक्षायरूप्यात्रिषु इक्ष्वाकारगिरौ च कुण्डलनगे द्वीपे च नन्दीश्वरे शैले मनुजोत्तरे जिनगृहा कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् कैलासे वृषभस्य निर्वृतिमहि वीरस्य पावापुरे चम्पायां वसुपूज्य सच्चिनपतेः संवेदशैले हताम् शेषाणामपि चोर्जयन्त शिखरे नेमीश्वरस्यार्हतो निर्वाणावनयः प्रसिद्धविभवाः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् सर्पोहारलता भवत्यसिलता सत्पुष्पदा मायते सम्पद्येतरसायनं विषमपि प्रीतिं विधत्ते रिपुः देवायान्ति वशं प्रसन्नमनसः किं वा बहु ब्रूमहे धर्मादेव नभोऽपि वर्षति नगैः कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम् योगैर्भावतरोत्सवो भगवता जन्माभिषेकोत्सवो यो जातः परिनिष्क्रमेण विभवो यः केवलज्ञानवा यः कैवल्यपुरप्रवेशमहिमा सम्पादितः स्वर्गिभिः कल्याणानि च तानि पञ्च सततम्
कुर्वन्तु ते मङ्गलम् कुर्वन्तु मे मङ्गलम्। इत्थं श्रीजिनमङ्गलाष्टकमिदम् सौभाग्यसम्पत्करम् कल्याणेषु महोत्सवेषु सुधियस्तीर्थङ्कराणामुषः। ये शृण्वन्ति पठन्ति तैश्च सुजनैर्धर्मार्थकामान्विता लक्ष्मीराश्रयते व्यपायरहिता निर्वाणलक्ष्मीरपि निर्वाणलक्ष्मीरपि निर्वाणलक्ष्मीरपि।